अस्य श्री आदित्यकवच स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीं बीजं नीं शक्तिः सूं कीलकं मम आदित्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् जपाकुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं जायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचम् घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः